सव्याय च वातपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगवे च पशुपतये च नमः ओग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमः वृषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शंभवाय च मयो भवाय च नमो शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः तीर्थाय च कुल्याय च नमः षष्ठ्याय च प्रिण्याय च नमः शिकत्याय च नमः प्रवयाय च नमः कीगुंशिलाय च क्षयणाय च नमः कबीर्दने च पुलस्तये च नमः